अंबिकास्तव स्मितास्यां सुरां शुद्ध विद्यांकुराख्यां मनोरूपिणीं देवकार्योत्सुकां तां सुसिंहस्थितां चण्डमुण्डप्रहारां नमाम्यामम्बिकामम्बु जाते क्षणां तां सुमेरुस्थितां सर्वभूषाविभूषां जगन्नायिकां रक्तवस्त्राविताङ्गां तमोभञ्जिनीं मीनसादृश्यनेत्रां नमाम्यम्बिकाम् अम्बु जाते क्षणां तां शिवाङ्गीं भवानीं ज्वलदक्त्रजिह्नां महापापनाशां जनानन्ददात्रीं लसद्रन्तमालां धरन्तीं दराद्यां नमाम्यम्बिकामम्बुजाते क्षणां तां सदा मङ्गलां सर्वधर्मस्वरूपां सुमाहेश्वरीं सर्वजीवचरण्यां तटित्सोज्ज्वलां सर्वदेवै प्रणम्यां नमाम्यम्बिकामम्बुजते जाते क्षणां तां सहस्राब्जरूढां कुलान्दस्थितैकां सुधागर्भिणीं मूलमन्त्रात्मरूपां सुराह्यादिनीं शूरनन्दां धरित्रीं नमाम्यम्बिकामम्बु जाते क्षणां ताम्.